श्री कृष्ण प्रेमी महाप्रभुना विरचितः श्री कृष्ण भक्ति रसोदयम् पंचम परिच्छेद श्री कृष्ण लीला वर्णनम्। तस्मिन् वृन्दावने रम्ये भगवान् व्रजमोहनः राधाया वल्लवीभिश्च रमते रसनायकः मुरलीगीतमाधुर्य मुग्धगोपवधूगणे मुकुन्दो रमते नित्यम् आत्मारामोऽपि लीलया। द्वे लीले राधिकेशस्य नित्या च व्यावहारिकी यस्या लीला रसं सर्वं जानाति व्यासनन्दनः। नित्ये सूक्ष्मतमे दिव्ये सच्चिदानन्दविग्रहे वृन्दावने मुकुन्दस्य नित्यलीला प्रकाशते। मत्स्यकूर्म श्रीनृसिंह रामकृष्णादिरूपवान् अवतीर्णो हरिर्लोके करोति व्यवहारिकीम् अवस्थात्रय निर्मुक्तं गुणत्रय विवर्जितम् अप्रमेयं चिन्मयं च वृन्दारण्यं विराजते। तत्र सेवा मुकुन्दस्य मनोवाक्काय वृत्तिभिः कुर्वन्ति गोपिका सर्वा राधया सह सर्वदा। मुरलीवादनं चैव पुष्पकन्दुककेलिका गोपीवस्त्रापहरणं जलक्रीडा च राधया। तरिलीला द्यूतलीला कुञ्जलीला च राधया धृतिलीला धानलीला रासलीला च डोलिका आश्लेषणं चुम्बनं च नर्तनं गानमेव च अस्पृश्य नेत्रबन्धादि लीलाश्चापनुधावनम्। कृष्णस्य प्राकृता लीला एवं सन्ति सहस्रशः ता श्रुत्वा श्रद्धया नित्यं मानवस्तन्मयो भवेत्। दिव्यमङ्गलरूपस्य कल्याणगुणशालिनः गीयन्ते बहुधा लीला वैष्णवै श्रीशुकादिभिः। संयुक्तो राधया नित्यं ता लीला नित्यनूतनाः करोति भगवान् कृष्णो दिव्यबृन्दावने हरिः। अप्रमेया हि ता लीला कृष्णस्य परमात्मनः अप्राकृतत्वाध्यानेन जानीयात् भाग्यवान् क्वचित्। अद्य कृष्णस्य वक्ष्यामि लीलां च व्यावहारिकीं श्रुत्वा यां श्रद्धया मर्त्यः परमानन्दमाप्नुयात्। आदौ नन्दस्य भवने श्रीकृष्णजननोत्सवः पूतना मोक्षदानं च शकटासुरभञ्जनम्। तृणावर्तवधो मात्रे विश्वरूपप्रदर्शनं नवनीतदधिक्षीरहरणं बालकैः सह गर्गस्यागमनं नाम करणं केशवस्य च उलूकले बन्धनं च यमलार्जुनभञ्जनम्। यात्रा वृन्दावनायात गोवत्सानां च पोषणं वत्सासुरवधश्चैव बकासुरविधारणम् अगमुक्तिप्रदानं च ब्रह्मणश्चातमोहनं कालीयानुग्रहश्चैव तथा धावग्निभक्षणम् गोपीवस्त्रापहरणं वरुणानन्तमोचनं कृपा च यज्ञपत्नीषु क्रीडा गोपकुमारकैः गोवर्धनस्योद्धरणं वृषभासुरमर्दनम् अक्रूरागमनं तस्मै विष्णुरूपप्रदर्शनम् मालाकार अनुग्रहश्च निग्रहो रजकस्य च वायकस्य अनुग्रहश्च कुब्जा चन्दनधारणम्
धनुर्भङ्गो हस्तिभङ्गो मल्लसंहार एव च अथ कंसवधश्चैव दीनानां रक्षणं तथा आचार्यपुत्रानयनम् उद्धवप्रेषणं ततः मुचुकुन्ता अनुग्रहश्च रुक्मिणी उद्वाह एव च सत्यभामादिमहिषी विवाहो मुरमर्दनं गार्हस्थ्या धर्माचरणं शिशुपालवधस्ततः पाण्डवानां पालनं च द्रौपदी रक्षणं तथा शाकान्नभक्षणं तस्या धौत्यं सारथ्यमेव च विदुरा अनुग्रहश्चैव समरः कौरवः सह पार्थं प्रपन्नमुद्दिश्य शास्त्रतत्त्वार्थबोधनं भीष्ममुक्तिप्रदानं च धर्मपुत्राभिषेचनं परीक्षिद्रक्षणं चैव संहारस्वकुलस्य च उद्धवानुग्रहश्चैव देवानां प्रार्थना तथा अन्तर्धानं भगवतः श्रीमद्भागवतार्णवे अजोऽपि सन्नव्ययात्मा भगवान् पुरुषोत्तमः अनुग्रहाय भक्तानाम् अवतीर्णो भवेन्मुहुः अवतीर्णो तथा कृष्णे भक्तेषु कृपया भुवि नित्यमुक्तासुरायस्तम् अनुगच्छन्ति माधवम् पंचमः परिच्छेदः समाप्तः।